अन्यथा भावः। मेधापुरनामके ग्रामे उदयः नाम कश्चन युवकः वणिक् आसीत्। वाणिज्यप्रतिभा, परिश्रमशीलता, दूरदर्शिता च तस्मिन् विशेषतः आसीत्। अतः तदीयं वाणिज्यं दिने दिने वर्धते स्म। अतः 25तमे वयसि एव सः ग्रामस्य प्रमुखवणिक् जातः। पुत्रस्य प्रगतिं दृष्ट्वा तदीयौ मातापितरौ अपि सन्तुष्टौ। एकदा पिता उदयम् अवदत्, पुत्र, वाणिज्ये व्यग्रः भवान् अद्यावधि विवाहप्रस्तावम् अग्रे सारयन् आसीत्। इदानीं तु वाणिज्ये स्थिरता आगता अस्ति। भार्गवं प्रति किमपि उत्तरं वक्तव्यं खलु अस्माभिः? यदि वयं सूचयेम तर्हि विवाहनिश्चयार्थं ते आगच्छेयुः इति। भार्गवस्य उदयपरिवारस्य च वाणिज्यव्यवहारस्य कारणतः मैत्री आसीत्। भार्गवस्य पुत्री अरुणा उदयात् 5 वर्षेभ्यः कनीयसी। उदयारुणयोः विशेषपरिचयः यद्यपि न आसीत्, तथापि परिचिताः चिन्तयन्ति स्म यत् एतौ अचिरात् एव पतिपत्न्यौ भविष्यतः इति। भार्गवविषये उदयस्य आदरः आसीत्, यतः आबाल्यात् परिचयः आसीत् तस्य। भार्गवः विनोदशीलः आसीत्, अतः सर्वे बालाः तं विशेषतः इच्छन्ति स्म। भार्गवस्य कृषिभूमिः अपि विशाला आसीत्। ग्रामस्य प्रमुखः अपि आसीत् सः। भवन्तः यथा इच्छन्ति तथा इति वदन् उदयः विवाहप्रस्तावस्य सम्मतिं सूचितवान्। एतेन सन्तुष्टौ तदीयौ मातापितरौ भार्गवं प्रति वार्तां प्रेषितवन्तौ। किन्तु एतां वार्तां श्रुतवती अरुणा मातरम् उक्तवती यत् अहम् उदयं न परिणेष्यामि इति। मात्रा कारणं पृष्ट्वा सा अवदत्, 5 वर्षेभ्यः पूर्वं यदा सः अत्र आगतः आसीत्, तदा अहं तं ग्रामं दर्शयितुं नीतवती। तत्समये सः वाचालतया मां मा पीडयतु रे इति उक्तवान्। तादृशं गर्वपिण्डम् अहं सर्वथा न परिणेष्यामि इति। तदा तस्याः माताः सन्ती उक्तवती, कदाचित् सः किञ्चित् कोपं दर्शितवान् स्यात्, किन्तु किं तेनैव कारणेन विवाहः निराक्रियते? उत्तमः, बुद्धिमान्, धनसम्पन्नः तरुणः सः। तस्य परिणयतः भवत्याः जीवनं सुखमयं भविष्यति इति। अम्ब, तस्मिन् मम अनुरागः सर्वथा नास्ति, अतः तं परिणेतुं न इच्छामि अहम्। भवती एतद्विषये अनुरोधं मा करोतु इति उक्तवती अरुणा। पत्न्याः मुखतः अरुणायाः आशयं ज्ञात्वा भार्गवः हसन् अवदत्, एषा काचित् अल्पा समस्या। विवाहतः पूर्वं 3-4 दिनानि तौ यदि सहैव वासं कुरुतः तर्हि सर्वं सम्यक् भविष्यति इति। ततः सः उदयस्य पित्रे सन्देशं प्रेषितवान्। कन्यादर्शनार्थं वरपरीक्षायाः आगच्छन्ति इति तु सम्प्रदायः, किन्तु अरुणा न अदृष्टपूर्वा। अतः वधूदर्शनकार्यक्रमादिकं नितरां कृत्रिमं स्यात्। अतः विवाहप्रस्तावं किमपि अविसूच्य उदयः कदाचित् अत्र प्रेषणीयः इति वयं प्रार्थयामः। तस्य दर्शनानन्तरं चिरकालः अतीतः। तद्दर्शनकुतूहलिनः स्मः वयम् इति। एतां वार्तां प्राप्य उदयस्य पिता तम् आहूय असूचयत्,
घनपुरे निर्मिताः कौशेयशाटिकायाः सुप्रसिद्धाः। अत्र नगरे तस्य मूल्यम् अधिकम्। धनपुरम् एव गतं चेत् अल्पमूल्येन ताः क्रेतुं शक्याः। विविधाः प्रकाराः अपि तत्र प्राप्यन्ते। एतस्मिन् कार्ये भार्गवः भवतः साहाय्यं करिष्यति। भार्गवगृहे एव वासं कृत्वा कार्यं साधयितुम् अर्हति अपि भवान् इति। उदयः रात्रौ भोजनं समाप्य अश्वशकटकम् आरुह्य घनपुरं प्रति प्रस्थितवान्। अनन्तरदिने प्रातः सः भार्गवस्य गृहस्य पुरतः उपस्थितः। तस्मिन् समये अरुणा अङ्गणे रङ्गवल्लीं लिखन्ती आसीत्। तस्याः माता पार्श्वे स्थित्वा पुत्र्याः कौशलं सन्तोषेण परिशीलयन्ती आसीत्। उदयस्य दृष्टिः अरुणायां पतिता। तस्याः सौन्दर्यं सा निर्निमेषदृष्ट्या पश्यन् स्थितवान्। अरुणा अपि तं दृष्टवती। सा झटिति उत्थाय लज्जया अन्तः धावितवती। उदयस्य नेत्रयोः पुरतः शून्यता। तावता अरुणायाः माता तम् अभिज्ञाय सन्तोषेण अवदत्, अये उदय, आगच्छतु अन्तः। एषा भवता दृष्ट्वा न अन्या अस्माकं पुत्री अरुणा एव। 5 वर्षेभ्यः पूर्वं दृष्ट्वा आसीत् खलु सा। तदा सा बालिका आसीत्, इदानीं प्रवृद्धा सा इति। यावत् उदयः अन्तः आगतः तावता भार्गवः कोपेन पत्नीम् अवदत्, प्रातः एव कः कोलाहलः भवत्याः। उदयः आकाशतः न पतितः खलु। आगतः सः 2-3 दिनानि तिष्ठेत् एव। अल्पस्य एतस्य विषयस्य निमित्तं मम निद्रा किमर्थं नाशिता भवत्या इति। एतत् श्रुतवतः उदयस्य उत्साहः झटिति नष्टः। सः चिन्तितवान् यत् मम आगमनं भार्गवस्य प्रियं न जातम् इति। किन्तु किञ्चित् कालानन्तरं यदा सः उत्थाय आगत्य प्रीत्या कुशलादिकं विचार्य सम्भाषणम् अकरोत्, तदा किञ्चिदिव सन्तुष्टः अभवत् उदयः। तथापि मनसः कोणे असन्तोषः कश्चन आसीत् एव। ततः सः स्वस्य आगमनोद्देशम् अवदत्। तदा भार्गवः चिन्तितवान्, वास्तविकं कारणम् अवदता एतस्य पित्रा युक्तम् एव आचरितम् इति। सः उदयम् अवदत्, एतद्विषये मया एव आगन्तव्यम् इति नास्ति। अरुणा अपि भवान् इव व्यवहारचतुरा अस्ति। सा अत्रत्यान् सर्वान् तन्तुवायान् वस्त्रवैविध्यानि च जानाति। ताम् अपि सर्वे जानन्ति। अतः तया सह गतं चेत् भवतः इष्टं क्लेशं विना सिद्धं भविष्यति इति। उदयः स्नानादिकं समाप्य उपहारार्थम् उपविष्टवान्। तदा भार्गवः पुत्रीम् उद्दिश्य, वत्से, उदयः शाटिकाः क्रेतुम् इच्छति। तं तन्तुवायानां गृहं नयतु। शाटिकाक्रयणे तस्य साहाय्यं करोतु। ग्रामसमस्यानां निवारणार्थं मया कुत्रचित् गन्तव्यम् अस्ति। एषोऽहम् आगच्छामि इति उक्त्वा ततः निर्गतवान्। यावत् उदयस्य उपाहारः समाप्तः तावता अरुणा अपि सन्नद्धा जाता। प्रस्थानसमये सा पृष्टवती, कीदृशग्राहकाणां निमित्तं शाटिकाः क्रेतव्याः भवता इति। ग्राहकाः विविधाः भवन्ति। तेषां निमित्तं मया शाटिकाः क्रेतव्याः इति अवदत् उदयः। तत्तु सत्यम्। तथापि तेषाम् आर्थिकस्तरः खलु मनसि स्थापनीयः। निर्धनाः क्रीणन्ति उत मध्यवर्गीयाः क्रीणन्ति उताहो धनिकाः इति निश्चित्यैव शाटिकाः नेतव्याः इति अवदत् अरुणा। वाणिज्यस्य सूक्ष्मांशान् अपि जानाति भवती इति साभिमानम् अवदत् उदयः।
तयोः पूर्वतनस्य मेलनस्य अनन्तरं 5 वर्षाणि अतीतानि आसन्। तत्काले अरुणा बालिका आसीत्। तस्याः व्यवहारे चाञ्चल्यं दृश्यते स्म। उदयः अपि धार्ष्ट्यवान् कोपशीलः च आसीत्। किन्तु इदानीम् उभयत्र अपि परिवर्तनम् अस्ति। अरुणा सुन्दरी तरुणी सती औचित्यविषये अवधानवती अस्ति। उदये अपि व्यवहारगाम्भीर्यम् आगतम् अस्ति। पूर्वं यच्चित्रं मनसि आसीत् तस्य परिवर्तनार्थम् उभौ अपि विशेषतः प्रयतमानौ आस्ताम्। एतस्मिन् ग्रामे शुद्धकौशेयशाटिकाः अपि लभ्यन्ते उत सर्वाः कृत्रिमकौशमय्यः इति अपृच्छत् उदयः। यद्यपि एतत् सर्वं विवरणं सः जानाति स्म एव, तथापि वार्तालापस्य अनुवर्तनार्थं सः तथा अपृच्छत्। अस्माकं ग्रामे 50 तन्तुवायाः स्युः। तेषु 5 एव शुद्धकौशेयशाटिका निर्मातारः। तेषां शाटिकाः देशे सर्वत्र विदेशान् प्रति च गच्छन्ति इति उत्तरं दत्तवती अरुणा। एतादृशं वार्तालापं कुर्वन्तौ तौ दीर्घकालं यावत् गृहे एव स्थितवन्तौ, बहिः न गतौ एव। अनन्तरदिने प्रातः कश्चन कृषिकः भार्गवं नेतुम् आगतवान्। तत्समये भार्गवः न उत्थितः आसीत्। अरुणा तं कृषिकं सूचितवती, पिता निद्रामग्नः अस्ति, भवान् एव तम् उत्थापयतु इति। कृषिकः यदा तम् उत्थापितवान् तदा भार्गवः तं सम्यक् निन्दितवान्। ततः अल्पे एव काले तेन सह निर्गतवान् सः। उपाहारादिकं समाप्य अरुणा उदयः च गृहात् निर्गतवन्तौ। किन्तु तौ शाटिकादर्शनार्थं तु न गतौ। अरुणा तस्मै मन्दिराणि दर्शितवती, नदीं दर्शितवती, प्रकृतिसौन्दर्यं दर्शितवती, अन्यान् अपि ग्रामविशेषान् दर्शितवती। उदयः अरुणायाः सौन्दर्यं दृष्ट्वा यथा तस्याः व्यवहारम् उत्साहं च दृष्ट्वापि नितरां व्यामुग्धः। सायं तौ गृहं प्रत्यागतवन्तौ। अरुणायाः माता उदयं पृष्टवती, अरुणा किम् अरोचत भवते इति। लज्जाकारणतः उदयः तां किमपि न उक्तवान्। अनन्तरं सा पुत्रीम् अपि एकान्ते पृष्टवती, किम् उदयः भवत्याः इष्टाय जातः इति। अरुणा किमपि उत्तरं न उक्तवती। तस्याः मनः तु वदति स्म, उदयः यद्यपि मम प्रियः जातः, तथापि 5 वर्षेभ्यः पूर्वं दृष्ट्वा तदीया रूक्षव्यवहाररूपा मूर्तिः अद्यापि मनस्तः न निर्गता इति। रात्रौ यदा सर्वे भोजनार्थम् उपविष्टाः आसन्, तदा भरतः नाम कश्चन कृषिकः आगत्य भार्गवम् अवदत्, श्वः प्रातः कूपखननार्थं भवता मुहूर्तः सूचितः अस्ति। मुहूर्तकाले भवता अवश्यम् उपस्थातव्यम् इति। मुहूर्तस्तु उषसि एव अस्ति इति मम स्मरणम्। उषसि उत्थानं मम क्लेशाय, अतः मुहूर्तकाले अहम् उपस्थातुं न शक्नोमि। मया न उपस्थितं चेदपि कार्यं तु सिद्ध्येत् एव। अतः श्वस्तनमुहूर्ते कार्यं निर्वर्तयतु भवान् इति अवदत् भार्गवः। एवं तर्हि भवतः यदा समयः तदा मया मुहूर्तः निश्चेतव्यः भवेत्। यतः मुहूर्तकाले भवतः उपस्थितिः भवेत् एव। भवान् पूज्यः, भवतः आशीर्वादं विना इतः पूर्वं मया किमपि कार्यं न कृतम्, अग्रे अपि न करिष्यते। एतत् अपि कार्यं भवतः आशीर्वादं विना अहम् आरब्धुं सर्वथा न इच्छामि इति अवदत् भरतः। किं मम निमित्तं मुहूर्तानन्तरस्य अन्वेषणम्
अहं तु अल्पः। वस्तुतः मुहूर्ताः अस्माकं समयावकाशं मनसि निधाय न प्राप्यन्ते। यदा मुहूर्तः प्राप्यते तदा मानवैः अस्माभिः समञ्जनं करणीयम्। यः एवं न करोति सः असज्जनः भवेत्। अहं तु तादृशः भवितुं न इच्छामि। अतः मुहूर्तानन्तरस्य अन्वेषणं सर्वथा न आवश्यकम्। अहं श्वः एव आगमिष्यामि। प्रातः माम् उत्थापयितुं कमपि प्रेषयतु भवान् इति असूचयत् भार्गवः। कस्यचित् प्रेषणेन किम्? अहं स्वयम् आगत्य भवन्तम् उत्थाप्य नेष्यामि। भवतः उपस्थितिः अत्यावश्यकी मम इति उक्त्वा ततः निर्गतवान् भरतः। तदा उदयः भार्गवम् अपृच्छत् आश्चर्येण, प्रातःकाले कोऽपि भवतः निद्राभङ्गं करोति चेत् भवान् तद्विषये कुपितः भवति। एवं स्थिते अपि भवता भरतः किमर्थम् आहूतः? अनन्तरकाले कदाचित् आगच्छतु इति सूचयितुं शक्यम् आसीत् खलु भवता इति। एतत् श्रुत्वा भार्गवः उच्चैः हसन् अवदत्, प्रातः उत्थाय कस्यापि विषये कोपः न प्रदर्श्यते चेत् आदिनम् अहं निरुत्साही भविष्यामि। अतः उत्थानसमनन्तरमेव कोपं प्रदर्श्य आत्मनः समस्थितिं रक्षामि। किन्तु अहम् एकस्मिन् एव जने सर्वदा कोपं दर्शयितुं न शक्नोमि। अतः कोपप्रदर्शनार्थं प्रतिदिनम् एकैकं नूतनं प्राप्तुं प्रयत्नं करोमि। श्वः भरतः आगमिष्यति, तस्यापि इष्टं सिद्धं भविष्यति, ममापि इति। तदा उदयः अवदत्, कोपप्रदर्शनम् अपि भवतः दिनचर्यायाः एकम् अनिवार्यम् अङ्गम् इति अद्य मया ज्ञातम्। पूर्वं तु अहम् एतद्विषये अन्यथा भावं प्राप्तवान् आसम् इति। केचन बाह्यरूपेण यथा दृश्यन्ते तथा न भवन्ति आन्तरङ्गिकतया। दृष्ट्वा रूक्षाः इव दृश्यमानाः अपि वस्तुतः केचन शिष्टाः सौम्याः सद्भावपूर्णाः च भवन्ति। अतः बाह्यरूपम् एव परमप्रमाणं न इति उक्तवान् भार्गवः। एतत् श्रुतवत्याः अरुणायाः मनसि उदयविषयकः भावः पूर्णतः परिवृत्तः। उदये अपि तथैव। अस्मिन् एव दिने तौ मातरम् उक्तवन्तौ, आवां विवाहार्थं सन्नद्धौ स्वः इति। कथा समाप्ता।